चोदयति एतत् कर्तुं स्मारयति अहं विस्मरामि एतावता द्वितीया विभक्त्यर्थं या कर्मसंज्ञा अपेक्षिता तद्विधायकानि सूत्राणि कानि इति अधीतानि ततः वार्तिकमपि एकम् अधीतं वस्तुतः वार्तिकस्य प्रसङ्गः एव भिन्नः वर्तते कः प्रसङ्गः इति चेत् अकर्मकधातूनां प्रयोगे अपि केषाञ्चन कर्म इति संज्ञा भवति इति तद्वार्तिकं वदति अकर्मकधातूनां प्रयोगे केषां कर्मसंज्ञा भवति इति चेत् केषां भवति वक्तुं शक्नुवन्ति वा देशः कालो भावो गन्तव्योऽध्वा देशः कालः भावः गन्तव्योऽध्वा देशः नाम कः इति अर्थः रघुनाथन् महोदय देशः इत्युक्ते ग्रामसमूहस्य ग्रामसमूहस्यैव अत्र देश इत्यनेन ग्रहणम् एवं साधु अत्र गोदोहमास्ते इति वाक्ये गोदोहस्य कथं कर्मसंज्ञा कालवाचकत्वात् कर्मसंज्ञा वा भाववाचकत्वात् कर्मसंज्ञा वा कः वदति भाववाचकात् क्षम्यताम् अस्तु उक्तं खलु भाववाचकत्वात् कर्मसंज्ञा कालवाचकत्वात् कर्मसंज्ञा इति किमर्थं वक्तुं न शक्यते गोदोः कालः एव खलु वस्तुतः किन्तु अहोरात्रसमूहः नास्ति अत्र अत्र कालः नाम कः स्वीकर्तव्यः गोदोहनकाल किं प्रश्नः अत्र गोदोः कालः अपि गोदोहनमपि कालः एव खलु आम् कालः किन्तु अहोरात्रसमूहं नास्ति अत्र एवम् अतः क्रियापदस्य भावमेव दृश्यति भावः एव वर्तते एषः अहोरात्रसमुदायः नास्ति इति कृत्वा कालवाचकत्वाभावात् तत्र कर्मसंज्ञा न प्राप्ता अतः भाववाचकत्वात् कर्मसंज्ञा विधीयते गोदोहनस्य इति एवम् अनन्तरं ग्रामे स्वपिति इति प्रयोगः साधुर्वा ग्रामे स्वपिति इति प्रयोगः साधुर्वा अन्यः कश्चन वदेत् गुरुराजः वदति वा रवितेज महोदयः अन्ये केपि विश्वकुमार महोदयः अपि अस्ति खलु न महोदय नैव भवति किमर्थं न भवति राधा भगिनी ग्रामः एक तत् प्रदेशः अस्ति न तु कस्य कर्मसंज्ञा भवति कस्य भवति कर्मसंज्ञा इति पठितम् देशकालभाव सत्यम् अत्र ग्राम इति देशः नास्ति वा मार्गः नास्ति ग्रामसमूहः एव देशः तत्कारणात् ग्रामः अत्र देशसंज्ञा न प्राप्नोति एवं ग्रामसमुदायः अत्र देश इति शब्देन स्वीक्रियते केवलः ग्रामः ग्रामसमुदायः न भवति अतः अत्र कर्मसंज्ञापि न प्राप्नोति इति अधीतम् अनन्तरम् एतद्वार्तिकं भाष्यकृता नाङ्गीकृतम् इत्यपि नाम भाष्ये न दृश्यते नाङ्गीकृतम् इति न भाष्ये एतद्वार्तिकम् एवं न दृश्यते इति वदति तदनन्तरं अत्र व्याप्तिक्रियामाधारीकृत्यैव कर्मसंज्ञा नाम तं देशं व्याप्य तत्र स्वापक्रिया वर्तते अथवा आसक्रिया अस्ति इति एवं प्रकारेण व्याप्ति इत्यपि धातोः अर्थः स्वीक्रियते
तेन कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव सिद्ध्यति। अतः एतद् वार्तिकं नापेक्षते इति व्याख्यातारः बोधयन्ति। तावद् अधीतम् अस्माभिः पूर्वस्यां कक्ष्यायाम्। अधुना अन्यः विचारः अस्मिन्नेव वार्तिके। कः सः विचारः इति चेत् अकर्मकाः धातवः। वस्तुतः कर्म अस्ति चेत् सकर्मक अकर्मकयोः विग्रहवाक्यं दृष्टमीषत्। स्मरन्ति वा? अकर्मकः नाम कः, सकर्मकः नाम कः इति अस्माभिः बहुव्रीहिसमासत्वेन विग्रहवाक्यं किञ्चित् दृष्टं। सकर्मकः नाम कः? विद्यमानां कर्म सः विद्यमानां कर्म यस्य सः सकर्मक धातुः। यत्र कर्म विद्यते ते सकर्मकाः। अकर्मक नाम अकर्मक न विद्यमान कर्म येषां ते धातवः सकर्मकाः, अविद्यमानं कर्म येषां ते अकर्मकाः इति खलु अधीतम्। इति खलु? तेन किं भवति इति चेत् अधुना मासमास्ते, गोदोहमास्ते, एवं किं कुरून् स्वपिति, एतेषु वयं मासं कुरून् इति कर्मसंज्ञकान् पश्यामो वा न वा? आस इति यद्यपि अकर्मकः धातुः, स्वप इति यद्यपि अकर्मकः धातुः, तथापि तस्य प्रयोगे कर्म पश्यामो वा न वा? आम् आम्। कर्म सर्वे अवगच्छन्ति वा? लिखामि तिष्ठन्तु। अत्र एतत् कार्यं न करोति। अस्तु, तदधुना कार्यं न करोति वा? नोट्। अस्तु, कुरून् स्वपिति इति वाक्यमस्ति, अथवा मासमास्ते इति अस्ति वाक्यम्। आस इति अकर्मकः धातुः, स्वप इत्यपि अकर्मकः धातुः, परन्तु कुरून् इति कर्म दृश्यते न वा? दृश्यते। कुरून् इति कर्म दृश्यते। अतः विद्यमानकर्म वा न वा एषः? अयं धातुः विद्यमानकर्म अविद्यमानकर्म अविद्यमानकर्म न, कुरून् इति कर्म अस्ति न वा? कर्म एव। आम्, कर्म अस्ति। तथा मासम् इति कर्म अस्ति न वा? मासम् इत्यपि कर्म वर्तते, एवं कुरून् इत्यपि कर्म अस्ति। तर्हि कर्म अस्ति इति कृत्वा अयं विद्यमानकर्मकः, अतः किं भवेत्? कीदृशः धातुः स्यात् एषः? सकर्मक धातोः आदेश। सकर्मकः धातुः स्यात्, एवं खलु? आम्, सकर्म धातु। यदि सकर्मकः धातुः तर्हि कः क्लेशः? सकर्मकः धातुः चेत् प्रयोगे एतद् कार्यमेव न करोति। वन् नोट् किमर्थम् इति न वेद्मि। अहं पुनः प्रविशामि। एतस्मिन् किमर्थं कार्यं न करोति?
अत्र तत् कार्यं न करोति अहं वैट् बोर्ड् उपयुज्य वदामि अत्र पुरून् स्वपिति इति अस्ति एतत् किं वर्तते कर्म अस्ति खलु कर्म दृश्यते अतः एषः कः स्यात् सकर्मधातु सकर्मकः भवति वा इति प्रश्नः इतोपि निश्चयः नास्ति सकर्मकः इति स्वीक्रियते चेत् कः क्लेशः क्लेशः इत्यपेक्षया सकर्मके अकर्मके भेदः कः इति विचारयामः सकर्मकेभ्यः धातुभ्यः लट् लिट् इत्यादयः प्रत्ययाः कर्तरि अर्थे भवन्ति एवं सकर्मकः भवन्ति अकर्मकेभ्यः धातुभ्यः यदि धातुः अकर्मकः तर्हि भावे कर्तरि कर्म भावे भावे कर्तरि भवन्ति लट् लिट् इत्यादयः एवं भावे अपि भवन्ति लट् लिट् इत्यादयः लकाराः लट् लिट् लुट् इति लकाराः नाम वर्तमाने लट् भविष्यति लट् इत्यादयः सन्ति खलु ते लकाराः कस्मिन् अर्थे भवन्ति इति चेत् अकर्मकेभ्यः कर्तरि भावे भवन्ति सकर्मकेभ्यः कर्तरि कर्मणि भवन्ति इति सामान्यविधानं वर्तते लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण लः कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रं किं करोति लकाराः नाम लट् लिट् इत्यादयः ये लकाराः ते सकर्मकेभ्यः धातुभ्यः कर्तरि भवन्ति अकर्मकेभ्यः धातुभ्यः कर्मणि भवन्ति अवगतं वा इदं पूर्वम् अधीतमेव एतत् सर्वम् आम् अवगतं भगिनि एवं अकर्मकेभ्यः धातुभ्यः कर्तरि भावे लकाराः भवन्ति इति पूर्वं वयम् अधीतवन्तः यदि अधुना अयम् अकर्मकः धातुः कः अकर्मकः धातुः स्वप इति अकर्मकः धातुः कर्म दृष्ट्वा सकर्मकः अस्ति इति चिन्तयामः तर्हि स्वपधातोः कर्तरि अर्थे लकाराः भवन्ति कर्मणि अर्थे लकाराः भवन्ति भावे अर्थे भवन्ति वा लकाराः सकर्मकेभ्यः कर्तरि अथवा कर्मणि भवन्ति भावे अर्थे लट् लिट् इत्यादयः भवन्ति वा न भवन्ति ये अकर्मकाः धातवः तेभ्यः धातुभ्यः कर्तरि भावे भवन्ति लकाराः कर्मणि भवन्ति वा नैव भवन्ति यदि स्वप इति धातुः यः वर्तते यदि अयं सकर्मकः इति स्वीक्रियते तर्हि अस्मात् स्वप इति धातोः कर्तरि लट् भवति कर्मणि लट् भवति भावे लट् न स्यात् परन्तु भावे अपि लट् लिट् इत्यादयः लकाराः भवेयुः तथा प्रयोगाः अपि सन्ति इति एकः विषयः स्पष्टमिदम् अवगतं सर्वैः आं महोदय इति अयं विशेषः वर्तते अत्र कः विशेषः यदि कश्चन धातुः सकर्मकः भवति सकर्मकात् धातोः लट् लिट् इत्यादयः लकाराः कर्तरि कर्मणि भवन्ति अतः अकर्मकाः अपि धातवः
कर्म अस्ति इति दृष्ट्वा सकर्मकाः यदि सम्पन्नाः तर्हि सर्वदा अपि तस्मात् सकर्मकात् धातोः कर्तरि कर्मणि वा लडादयः भवेयुः। भावे अर्थे लट् लिट् इत्यादयः न भवेयुः, परन्तु लोके भावे अपि तेषां प्रयोगाः दृश्यन्ते। अतः अयं कश्चन दोषः, एषः वारणीयः। अतः किं वदति अत्र, समाधानं किं वदति इति चेत्, सकर्मकः अकर्मकः नाम यद्यपि विद्यमानं कर्म येषां ते इति तु अस्ति सत्यं, परन्तु तत्र कर्म इति पदेन कस्य ग्रहणम् इति चेत् द्रव्यं यदि कर्म भवति तादृशस्यैव कर्मत्वेन ग्रहणम्। अन्यदपि कर्म भवति, अन्यद् नाम अधुना कुरून् इत्यपि कर्म, कुरुदेशः अपि कर्म, मास इत्यपि कर्म, कालवाचकोऽपि कर्म, गोदोहः इति भाववाचकोऽपि कर्म वर्तते। एवं क्रोश इति गन्तव्योद्व मार्गवाचकः अपि कर्मसंज्ञकः अस्ति, परन्तु अत्र कर्म इत्यनेन द्रव्यकर्मणः एव ग्रहणं। कुत्र कर्म इत्यनेन, सकर्मक इत्यत्र कर्म इति पदेन कस्य ग्रहणं भवति, ये च द्रव्यं कर्मत्वेन लभन्ते, ये धातवः द्रव्यकर्माणः वर्तन्ते, नाम द्रव्यकर्मत्वेन विद्यमानाः इति सन्ति धातवः। अर्थात् ओदनं पचति, ओदनम् इति द्रव्यं कर्म, सः कालवाचकः। ஏன் வால்யூம் வரல? देशवाचकाः अथवा कालवाचकाः ये केऽपि सन्ति ते द्रव्य इति शब्देन नोच्यन्ते, तेषां व्यवहारः एव नास्ति। द्रव्यं नाम पदार्थविशेषः, देशः वा कालः वा भावः वा एते द्रव्यशब्देन न स्वीक्रियन्ते। स्पष्टमिदम्? ओदनं पचति, चित्रं पश्यति, पत्रं लिखति, एतानि सर्वाण्यपि द्रव्याणि वर्तन्ते। द्रव्याणां कर्मत्वेन प्रयोगः एतेषु धातुषु प्रयुक्तेषु, अतः एते कीदृशाः सन्ति, सकर्मकाः। परन्तु आस, स्वप, भू, एध, वृध, वृत, अस इति एते ये धातवः सन्ति, एते सर्वेपि अकर्मकाः एव सन्ति। नाम एतेषां प्रयोगे द्रव्यं कर्म न सम्भवति। स्पष्टं वा इदं? नमस्ते। एतद् अवगतं न वा? आं महोदय। सर्वे अवगतवन्तः खलु? द्रव्यं यदि कर्मत्वेन भवति तर्हि सः सकर्मकः, तथा नास्ति अन्यत् किञ्चित् कर्मत्वेन अस्ति, कालवाचको वा देशवाचको वा कर्मत्वेन अस्ति, तर्हि सः अकर्मकः एव। नाम सः धातुः अकर्मकः एव। तस्य धातोः प्रयोगे कालवाचकात् द्रव्यवाचकात् भिन्नं कर्म एव न सम्भवति। काल, द्रव्य एवं मार्ग, भाव एतेभ्यः भिन्नाः यदि द्रव्य कर्मत्वेन न सन्ति तर्हि ते अकर्मकाः एव धातवः। स्पष्टमिदं? सर्वैः अवगतं वा? उदाहरणम् उक्ति चेत् मासमास्ते इति अस्ति, इदमेव उदाहरणम्। अत्र मासम् इति कर्म वर्तते, परन्तु एतत् कालबोधकं कर्म। आस्ते इति आसधातोः प्रयोगे ओदनमास्ते अथवा ओदनमास्ते नाम ओदनं कर्मत्वेन न सम्भवति। तत्र आसधातोः प्रयोगे उदाहरणमेव तत् न सम्भवति, यतोहि वाक्यमेव अशुद्धं भवति। स्पष्टं वा? द्रव्य नाम कालभिन्नं, काल देशवाचकभिन्नं, मार्गवाचकभिन्नं, क्रियावाचकभिन्नं कर्म यदि न सम्भवति तस्य धातोः प्रयोगे तर्हि सः धातुः अकर्मकः एव इति। महोदय, यथा
कटे स्वपिति एवं कटे इत्यस्मिन् यतोहि कटः द्रव्यम् वर्तते अतः एव अत्र कर्म अकर्मधातु योगेपि तत्र कर्म संज्ञक न भवति कटम् इति शब्दम् तथा न अहं किम् अधुना वदामि अत्र वक्तव्यस्य अभिप्रायः कः इति चेत् एते धातवः कर्म कर्म नाम विद्यमानकर्मकाः सन्ति अतः सकर्मकाः भवन्ति वा इति एव प्रश्नः तदा एतत् समाधानं भवत्या किम् उच्यते कट इति कर्म नास्ति इति उच्यते कट कर्म नास्ति तत् सत्यं तत् सिद्धं च किमर्थम् अत्र देशवाचकेन ग्रामसमुदायस्यैव ग्रहणम् अतः एषः नास्ति ग्रामसमुदायः इति कृत्वा तत् कर्म न सम्भवति इति साधु परन्तु एते क्वचिद्वा कर्माणं प्राप्नुवन्ति कर्मसंज्ञकाः एतेषां धातूनां प्रयोगे अपि दृश्यन्ते अतः एते सकर्मकाः भवन्ति वा इति शङ्का अवगतं वा अवगतम् आम् महोदय पुनः शङ्कां ब्रवीति वा महोदय कुरून् स्वपिति मासमास्ते गोदोह यथा देवदत्तः ओदनं पचति तत्र ओदनम् इति कर्म दृश्यते न वा आम् दृश्यते महोदय ओदनमिति कर्म तत्र दृश्यते ओदनमिति कर्म दृश्यते इति कृत्वा सः विद्यमानकर्मकः अतः सकर्मकः धातुः देवदत्तः ओदनं पचति कर्म अस्ति अतः सः सकर्मकः धातुः तथा देवदत्तः मासमास्ते देवदत्तः मासमास्ते अत्र मासम् इति कर्म दृश्यते अतः आस इति धातुः अपि सकर्मकः वा एवं तथा न भवितुं शक्यते न इति एव वदति किमर्थम् एषः सकर्मः कुतो नास्ति अत्रापि कर्म अस्ति खलु इति चेत् समाधानं किं वदति यत्र कर्म कालवाचकः एवं देशवाचकः एवं क्रियावाचकः अनन्तरं मार्गवाचकः तस्मात् भिन्नं यदि कर्म अस्ति तस्मात् भिन्नं कर्म नाम देवदत्तः ओदनं पचति इत्यत्र ओदनम् इति कालवाचको वा न देशवाचको वा नैव क्रियावाचको वा नास्ति एवं मार्गवाचकः अपि नास्ति एतेभ्यः चतुर्भ्यः भिन्नः वर्तते एषः अतः एतत् अयं पच इति धातुः सकर्मकः परन्तु यः अन्यः वर्तते आस धातुः प्रयुक्तः तत्र देवदत्तः ओदनम् आस्ते इति प्रयोगः सम्भवति वा नैव असाधु प्रयोगः सः अत्र कालवाचकात् देशवाचकात् भिन्नं कर्म एव न सम्भवति अतः अयं पच इति धातुः कीदृशः पच इति धातुः सकर्मकः पच इति धातुः सकर्मकः पच साधु आस इति धातुः अवगतं तदेव आस धातुः सकर्मको वा अकर्मकः अकर्मकः केवलं नाम केवलं कालदेश मार्गवाचके नाम वाचकाः सन्ति चेत् कर्माणि भवन्ति किम् उक्तं नाम कालवाचकः अथवा कालदेशमार्गवाचकाः वाचकानि पदानि भवन्ति चेत् तानि कर्माणि इति भवन्ति तानि कर्माणि सन्ति परन्तु एते सकर्मकाः न भवन्ति तदेव अवगतम् आम् आम् भगिनि धन्यवादः अवगतम् वस्तुतः तथा उदाहरणं वाक्यं यदि वदामः परन्तु तद् असाधुवाक्यं भवति अवगतं वा शान्ता भगिनी अवगतं भगिनि एवम् अधुना सर्वे अवगतवन्तः खलु सकर्मक अकर्मक विचारः कथम् अस्ति अत्र इति आम् एतेन किं सिद्धम् किं देविका भवती अस्ति न वा भवत्याः स्वरः एव न श्रूयते न अस्मि अस्तु
अतः मासमास्ते गोदोहमास्ते इत्यादिषु कर्म अस्ति चेदपि एते धातवः अकर्मकाः एव। एते धातवः कीदृशाः सन्ति? अकर्मकाः एव सन्ति। अकर्मकाः इति कारणेन कर्मणि प्रयोगः भवति न वा इति भवतु, तदनन्तरं विचारयामः। भावे प्रयोगः सिद्ध्यति न वा? आम् भावे प्रयोगः सिद्ध्यति न वा? सिद्ध्यति। सिद्ध्यति। स्पष्टमेतत्? सिद्ध्यति। एतावत् सर्वैः अवगतं खलु? आं महोदय। अवगतं भगिनि, अवगतम्। एतेन सह अत्र अन्यः अपि एकः विशेषः अस्ति। अत्र मासं कुरून् इति कर्माणि दृश्यन्ते इति कृत्वा एतेषां कर्मणि अपि प्रयोगः साधुः। अवगतं वा? मासमास्ते गोदोहमास्ते इत्यादिषु आस इति यद्यपि वस्तुतः अकर्मकः, परन्तु अस्य प्रयोगे कर्म किञ्चित् दृश्यते खलु, अतः कर्मणि अपि प्रयोगः साधुर्भवति, भावे अपि प्रयोगः सिद्ध्यति। कर्तरि प्रयोगः तु भवत्येव। कर्तरि अपि प्रयोगः भवति, कर्मणि अपि प्रयोगः भवति, भावे अपि प्रयोगः भवति इति त्रिषु अपि प्रयोगाः अत्र भवन्ति इति व्याख्यातारः वदन्ति। स्पष्टमिदं? तदेव अनन्तरं पीपीटी तत्र तदेव लिखितम्। आं भगिनि, स्पष्टम्। प्रयोगविचारः। प्रयोगविचारः नाम कः? कर्तरि कर्मणि भावे इति प्रयोगविचारः। कालवाचकाः, देशवाचकाः, क्रियावाचकाः कर्मत्वेन सन्ति चेदपि अकर्मकः सकर्मकः न भवति। अकर्मकः सकर्मकः न भवति नाम कः अर्थः इति चेत् वाक्यस्य पठने एवं भवेत्। कालवाचकाः, देशवाचकाः, क्रियावाचकाः कर्मत्वेन सन्ति चेदपि अकर्मकः सकर्मकः न भवति। नाम अकर्मकः धातुः सकर्मकः न भवति। तेन कर्मसंज्ञा अस्ति इति कारणेन कर्मणि प्रयोगः भवति। कर्मसंज्ञा तु वर्तते, अतः कर्मणि अपि प्रयोगः भवति। यथा कर्मणि प्रयोगे कथं भवति वाक्यं जानन्ति खलु सर्वे? कर्मणि प्रयोगे वाक्यं कथं भवेत्? कर्मणि प्रयोगे वाक्यं कथं भवति इति स्मरन्ति न वा? लट् लकारे न, लकारः भवतु। अहं किं पृच्छामि, कर्मणि प्रयोगः यदि अस्ति तर्हि वाक्ये कर्तृपदं कस्यां विभक्तौ भवति, कर्मपदं कस्यां विभक्तौ भवति इति प्रश्नः। तृतीया विभक्त्यां भवति। महोदय, कर्ता तृतीया विभक्तौ भवति, कर्म प्रथमा विभक्तौ भवति। कर्म प्रथमा विभक्तौ भवति, कर्ता तृतीया विभक्तौ भवति, क्रिया कर्म अनुसृत्य भवति इति खलु? अतः आं भगिनि। अतः किं भवति? देवदत्तः मासमास्ते इति प्रयोगः। देवदत्तः मासमास्ते इति कर्तरि प्रयोगः। एतदत्र दर्शितम्, अत्र पीपीटी मध्ये एव अस्ति। देवदत्तः मासमास्ते इति कर्तरि प्रयोगः। तस्य कर्मणि प्रयोगे आस्यते इति कर्मणि सिद्धम्। आस्यते इति कर्मणि कर्ता वर्तते देवदत्तः, तस्मात् का विभक्तिः? तृतीया। कर्तृसंज्ञका तृतीया, अतः देवदत्तेन आस्यते। कर्मसंज्ञकः कः? मास इति। मासं। तस्मात् का विभक्तिः? प्रथमा विभक्तिः। कर्मणि प्रयोगे किं सिद्धं? देवदत्तेन मासः आस्यते इति सिद्धम्। भगिनि,
कृतं किमर्थं मासमासे मीन्स् किमर्थं किं मासमासे देवदत्ता अर्थं न अर्थः मासः यावान् कालः तावत् पर्यन्तं सः तिष्ठति तत्र अवगतं वा आसधातोः उपवेशनमर्थः स्थितिः इति अर्थः मासं यावत् सः तत्रैव स्थितवान् इति स्पष्टम् उपविष्टवान् इति वा तथा प्रसङ्गात् ज्ञायन्ते धन्यवादः अतः देवदत्तः मासमास्ते इति कर्तरिप्रयोगः यदि अस्य कर्मणि प्रयोगः कर्तव्यः तर्हि कथं भवति देवदत्तेन मासः आस्यते इति कर्मणि प्रयोगः साधुः तथा अयं तु अकर्मकः धातुः अस्ति एव आसधातुः अकर्मकः अस्ति एव अकर्मकः इति कारणेन कथं भावे प्रयोगः भवति भावे प्रयोगः कथं भवति इति जानन्ति वा भावे प्रयोगे वाक्यं कथं भवति कर्ता कस्यां विभक्तौ भवति भावे प्रयोगे तृतीया कर्ता तृतीया विभक्तौ भवति बालकेन पठ्यते सः कर्मणि कर्मणि नाम तथा यदि वक्तुं नेच्छन्ति इति विषयश्चेत् सः विषयः परः बालकेन ग्रन्थः पठ्यते इति चेत् सः कर्मणि प्रयोगः ग्रामः गम्यते बालकेन हस्यते हस्यते एवं साधु बालकेन हस्यते बालके छात्रेण स्थीयते एवं गुरुणा भूयते वृक्षेण एध्यते अवगतं वा भावे प्रयोगे कर्तृसंज्ञकः यः वर्तते सः तृतीया विभक्तौ भवति देवदत्तेन मासः आस्यते सः कर्मणि प्रयोगः तर्हि देवदत्तः मासमास्ते इत्यस्य अस्तु एकक्षणम् अत्र लिखामि पुनः अद्य एतत् किमर्थं कार्यं न करोति इति न वेद्मि अकस्मात् स्थगितम् किं वर्तते देवदत्तः मासम् आस्ते इति कस्मिन् प्रयोगः एषः कर्तरि देवदत्तः अथवा देवदत्तेन मासः आस्यते एषः कस्मिन् प्रयोगः भावे कर्मणि भावे कर्तापि तृतीया विभक्तौ भवति कर्म विषयः एव नास्ति कर्मणः प्रसङ्गः एव नास्ति परन्तु कर्म अत्र दृश्यते अतः कर्मविषयकं वदन्ति न वदन्ति इति भिन्नम् एवं यदि भवति तर्हि एषः भावे अवगतवन्तो वा अवगतम् अधुना एतत् पश्यन्तु पीपीटी अत्र तथैव लिखितं तदेव किं कर्मसंज्ञा अस्ति इति कारणेन कर्मणि प्रयोगः भवति उदाहरणार्थं देवदत्तेन मासः आस्यते अत्र कर्म प्रथमा विभक्तौ कर्ता अनुक्तः इति कारणेन अनुक्ते कर्तरि तृतीया विभक्तिः देवदत्तशब्दात् अतः देवदत्तेन मासः आस्यते इति सिद्धम्
कालादयः कर्मणः सन्ति चेदपि एते धातवः अकर्मकाः एव, अतः भावेपि प्रयोगः भवति। तेन देवदत्तेन मासम् आस्यते इत्यपि प्रयोगः साधु। सामान्यतया भावे प्रयोगे वयं कर्मपदं न पश्यामः, एवं न वा? बालकेन स्थीयते, गुरुणा भूयते, वृक्षेण एध्यते, एतेषु कर्म किञ्चित् अस्ति वा? कर्म अस्ति। कुत्र? अकर्मकधातुषु कर्म न भवति खलु। बालकेन स्थीयते इत्यत्र कर्म एव नास्ति, अतः कर्मणः कर्मसंज्ञकस्य कस्यां विभक्तौ प्रयोगः इति विचारः एव न भवति। यतोहि कर्म न सम्भवति इति कृत्वा एव एते अकर्मकाः धातवः इति सिद्धम्। अतः बालकेन आस्यते अथवा बालकेन भूयते इत्यादिषु प्रयोगेषु भावप्रयोगेषु भावे प्रयोगः यदि अस्ति तत्र कर्मणः असम्भवात् कर्म संज्ञकं कस्यां विभक्तौ इति न विचारयामः सामान्यतया। परन्तु अनेन वार्तिकेन कालवाचकानां भाववाचकानां सर्वेषामपि कर्मसंज्ञा भवति इति उक्तत्वात् कर्मसंज्ञकाः भवन्ति अत्र, तेषां च द्वितीयान्तत्वेनैव प्रयोगः भवति। किमर्थं द्वितीयान्तत्वेन प्रयोगः? एते अकर्मकाः, अतः भावे प्रयोगः भवति। कर्मणः अभिधानं केनापि कर्तुं न शक्यते इति कृत्वा भावे कर्मसंज्ञकात् द्वितीया विभक्तिरेव भवति। स्पष्टमिदम्? आम्, स्पष्टम्। क्षणमेकम् आगच्छामि। सन्ति न वा अत्र? अस्मि सर्वे अपि मौनिनः, अतः महोदय एतत् विषयं नावगतम्। किमपि नास्ति। अत्र पश्यतु, सामान्यतया वयं लोके अकर्मकाणां धातूनां कर्तरि भावे प्रयोगं पश्यामः, एवं न वा? आम्। सकर्मकाणां कर्तरि कर्मणि प्रयोगं पश्यामः। परन्तु अत्र कालवाचक देशवाचकाः यदि कर्मत्वेन सन्ति तर्हि तादृशानाम् अकर्मकधातूनां कर्मणि अपि प्रयोगः भवति इत्येव विशेषः। स्पष्टम्? अधुना अवगतं वा सर्वैः? आम्, स्पष्टं महोदय। अधुना तावानेव सरलः विषयः मया जटिलः कृतः प्रायः। यद्यपि एते अकर्मकाः धातवः, परन्तु तेषां कर्मणि प्रयोगः सम्भवति। भावे प्रयोगस्तु भवति। भावे प्रयोगे अपि कर्मपदं द्वितीया विभक्तौ एव भवति इति विशेषः एतेषां विषये। इति अयं सर्वोऽपि विषयः मया कस्याञ्चित् व्याख्यायाम् अधीतः। का व्याख्या इति चेत् वदामि। लघुशब्देन्दुशेखरः इति नागेशेन रचितः कश्चन ग्रन्थः इति पूर्वम् उक्तः खलु, लघुशब्देन्दुशेखरः। तत्र व्याख्यानं वर्तते, अस्माकं गुरुभिः लिखितं तद् व्याख्यानं किम् इति चेत् बालबोधिनी व्याख्यानं। बालबोधिनी व्याख्या इति व्याख्या अस्ति। तस्यां व्याख्यायाम् अयं विषयः उक्तः। लघुशब्देन्दुशेखरस्य व्याख्यानं वर्तते बालबोधिनी इति। तत्र एते विषयाः व्याख्याताः सन्ति। कदाचित् यदि द्रष्टुमिच्छन्ति तर्हि तत्र द्रष्टुं शक्नुवन्ति। बालबोधिनी व्याख्या शेखरस्य। स्पष्टमिदम्? एतत् अन्तर्जाले उपलब्धं वा? एतद् विद्यापीठे एव उपलभ्यते। विद्यापीठेन प्रकाशितः सः ग्रन्थः।
अन्तर्जाले प्रायः नास्ति, यतोहि तस्य प्रकाशनमपि कृत्वा 10 वर्षाणि वा अथवा 12 वर्षाणि तथा एव। अस्तु महोदय। अहम् अथवा तस्य स्क्रीन्शाट् वा किमपि पश्यामि, अनन्तरं तत् प्रेषयिष्यामि कदाचित् द्रष्टुम् इच्छन्ति चेत्। अस्तु, एतावान् सर्वैः विषयः अवगतो वा? अत्र नास्ति। आं महोदय। अवगतं एकक्षणं पुस्तकमेव आनयामि, तिष्ठन्तु तर्हि। द्रव्यकर्मत्वाभावात् अत्र दृश्यते वा? अत्र अहं रेखाङ्कनमपि कृतवती। दृश्यते खलु? आमां दृश्यते। एषः अस्ति विषयः, अत्र सर्वोऽपि विवृतः। कालकर्मणा सकर्मकत्वात् कर्मणि लकारे आस्यते मासः इति भवति। द्रव्यकर्मणः अभावेन अकर्मकत्वात् भावे लकारे मासमास्यते देवदत्तेन इति प्रयोगः इति अत्र पङ्क्तयः एवं वर्तन्ते। अस्तु, एतावता एतस्य वार्तिकस्य विवरणं सम्पन्नं। स्पष्टमिदं? सर्वैः अवगतम्? अवगतम्। आं भगिनि। अवगतम्। अनन्तरं नूतनं सूत्रं वर्तते। अद्य अनेके विघ्नाः सन्ति, अहं क्षन्तव्या मध्ये। अनन्तरं सूत्रं वर्तते गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अनिकर्ता सनौ। अनन्तरं सूत्रं किं वर्तते? गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अनिकर्ता सनौ इति सूत्रम्। एतस्य पठनात् प्राक् कानिचन वाक्यानि पश्यामः वयम्। माता पुत्रं पाठयति। माता पुत्रं पाठयति। एवं गुरुः शिष्यं वनं गमयति। गुरुः शिष्यं वनं गमयति इति वाक्यानि अवगच्छन्ति खलु? गुरुः शिष्यं वनं गमयति इति एकं वाक्यं। माता पुत्रं पाठयति, पाठं पाठयति, अथवा माता पुत्रं श्लोकं पाठयति इति चिन्तयन्तु। एवं लिखामि। राधा भगिनी, भवत्याः ध्वनिः प्रायः अत्र गुरुः शिष्यं
ग्रामं गमयति इति पश्य ग्रामं गमयति इति वाक्यम् अन्यद् वाक्यं गुरुः शिष्यं श्लोकं पाठयति आदिखाद्योड्न माता शिशुं ओदनम् आदिखाद्योड्न क्षीरहिंसा तस्य ओदनं भोजयति इति इमानि वाक्यानि सन्ति एतानि अत्र भवन्तु अन्यानि वाक्यानि वर्तन्ते कथमिति चेत् माता पुत्र्या ओदनं पाचयति गुरुः शिष्येन श्लोकं लेखयति एवम् इतोपि पठति लिखति पश्यति गच्छति इतोपि अन्याः क्रियाः काः भवन्ति शाययति सः कर्मकः भवतु एतेषु वाक्येषु वयं विचारयामः अधुना अत्र गुरुः शिष्यं ग्रामं गमयति शिष्यं ग्रामं कस्यां विभक्तौ स्तः एता उभावपि द्वितीया ग्राममित्यपि द्वितीया एवं शिष्यं श्लोकम् अत्रापि द्वितीया एतदपि द्वितीया एवं शिशुम् ओदनम् अत्रापि एतद् उभयं द्वितीया विभक्तौ एकवचने वर्तते एवं न वा सत्यम् एतेषु सर्वेष्वपि वयं किं पश्यामः द्वितीयान्तद्वयं वर्तते इति पश्यामः सः एकः अनन्तरं गमयति पाठयति भोजयति इति प्रयोगाः सन्ति गमयति नाम कः गमयति नाम गच्छति गच्छति नाम स्वयं गच्छति गमयति नाम कः अर्थः गुरुः नयति नै प्रत्ययः नै प्रत्ययः अन्यस्य गमनं करो अन्यस्य गमनम् अयं करोति वा प्रेषयति वा नो चेत् नीत्वा गच्छति इति प्रेषयति अथवा नीत्वा गच्छति इति वा तत्र संशयः अस्ति अन्यस्य गमनक्रियां गमनक्रिया सर्वेपि कथं वक्तव्यम् इत्यत्र चिन्तयन्ति खलु प्रेरयति प्रेरयति सः एतत् कार्यं यथा कुर्यात् तथा कुर्वन्ति एवं न वा कारयित्री भावयित्री इति वदामः खलु मातरं जगदम्बा कुर्मः वयं परन्तु कारयित्री का वर्तते सा अस्ति शक्तिः एवं न वा एवम् अर्थात् अस्मिन् कर्तुं शक्तिर्वर्तते
परन्तु स्वयं शक्तिरस्ति वा इति चेन्न, सा अस्मान् प्रेरयति, अतः वयं तत् कर्म कुर्मः इति खलु वदन्ति। तथा अत्रापि हेतुमान् इति वदन्ति, हेतुमत्। हेतुमत्, हेतुः नाम कः? कर्तुः प्रयोजकः, यः कर्ता अस्ति। अधुना गुरुः शिष्यं ग्रामं गमयति इति वाक्यम्। अत्र गमनक्रियां कः करोति? शिष्यः। शिष्यः एव। अतः गमनक्रियायाः कर्ता कः? गुरुः। शिष्यः। शिष्यः। शिष्यः गमनक्रियायाः कर्ता खलु। एतं कर्तारं कः पुनः प्रयोजयति? प्रयोजयति नाम सः गमनक्रियां कुर्यात्। तथा कः करोति? प्रेरयति कः? गुरुः। अतः कर्तुः शिष्यस्य प्रेरकः प्रयोजकः कः? गुरुः। अतः गुरोः काचित् संज्ञा भवति, हेतु इति संज्ञा। गुरोः का संज्ञा? हेतु। हेतु नाम कारणं नास्ति, कारणम् इत्यपि अर्थः वर्तते, सः अपरः। अयं हेतुः कः इति चेत् कर्तुः प्रेरकः। स्पष्टम्? आम् स्पष्टम्। तथा यत्र कस्यचित् कर्तुः प्रेरकः अस्ति इति वदामः, तदा धातोः निच् इति प्रत्ययं कुर्मः। कं प्रत्ययं कुर्वन्ति? निच्। निच् इति निच् प्रत्ययं प्रत्ययम्। प्रयोजकः इति। प्रयोजकः नाम तस्याः क्रियायाः प्रेरक, नाम तां क्रियां कर्ता यथा कुर्यात् तथा प्रेरयति। अवगतम्? आम् अवगतम्। अतः तत्र हेतुः वर्तते, नाम हेतुमति निच् प्रत्ययः भवति इति कृत्वा गमयति, बोधयति, पाठयति, वादयति, चालयति, कारयति, एवं प्रेषानन्तरम् आयाति, लेखयति, दर्शयति, भोजयति इति एवं प्रयोगाः भवन्ति। एतेषां सर्वेषामपि भोजी, वादी, गमी, लेखी, दर्शी एते सर्वेपि निच् प्रत्यये कृते निष्पन्नाः। दृश इति धातुः निच् इति प्रत्ययः कृतः, तदा दर्शी इति सम्पन्नम्। गम इति धातुः निच् प्रत्ययः कृतः, गमी इति सम्पन्नम्। पठ इति धातुः निच् प्रत्ययः कृतश्चेत् पाठी इति सम्पन्नम्। एते सर्वेपि निजन्ताः धातवः। निजन्तानामपि पुनः धातु इति संज्ञा भवति, सनाद्यन्ताः धातवः इति सूत्रेण। एते सर्वेपि निच् प्रत्ययान्ताः धातुसंज्ञकाः सन्ति। एतेषु प्रयुक्तेषु क्वचित् वयं कर्तारमपि कर्मत्वेन पश्यामः। यथा शिष्यः गच्छति, शिष्यः ग्रामं गच्छति इति अस्ति। अत्र कर्ता कः अस्ति? शिष्यः कर्ता अस्ति। गुरुः ग्रामं गमयति शिष्यम्, अत्र कर्ता कः? शिष्य। द्वौ कर्तारौ स्तः। एकः कर्ता गुरुः, अपरः कर्ता शिष्यः। एवं शिष्यः। आम्। एकः गमनक्रियां करोति, एषः अन्यः तस्य प्रेरणक्रियां करोति। एवं न वा? आम्। एकः गमनक्रियां करोति शिष्यः, गुरुः किं करोति? शिष्यः यथा गच्छेत् तदर्थं प्रेरयति अयम्। एषः उपविष्टश्चेत् उत्थाप्य गच्छ गच्छ इति प्रेरयति तम्। अतः तत्र प्रेरणकर्तृत्वम् अस्ति, प्रयोजकत्वं वर्तते कस्य? गुरोः। स्वयं कर्तृत्वम् अस्ति, प्रयोज्यकर्तृत्वम् इति वदामः। प्रयोजककर्ता, प्रयोज्यकर्ता, द्वौ कर्तारौ स्तः। स्पष्टमिदम्? आं भगिनि, स्पष्टम्। तत् प्रदर्शयामि। एषः कः वर्तते? प्रयोजकः, कर्ता।
एषः प्रयोज्यः अयमपि वस्तुतः गमनक्रियायां केवलगमनक्रियायां कर्ता अस्ति शिष्यः ग्रामं गच्छति इति प्रयोगे अयमपि कर्ता वर्तते अवगतं न वा अवगतवन्तो वा सर्वेपि आं भगिनि आम् अवगतम् एतस्मिन् प्रयोगे शिष्यः ग्रामं गच्छति इत्युक्ते सति ग्राम इति कर्म अस्ति सामान्यतया कर्तुरीप्सिततमं कर्म इति सूत्रेण ग्रामस्य कर्मसंज्ञा भवति शिष्यः यः वर्तते सः वस्तुतः कर्ता यदा गुरुः आगत्य एतं प्रेरयति तदा शिष्यस्य कर्मसंज्ञा भवति कर्तुः कर्मसंज्ञा भवति कदा यदा कश्चन अन्यः आगत्य प्रेरणं करोति तं प्रेरयति तदा पूर्वं यः कर्ता आसीत् सः अधुना कर्मसंज्ञकः भवति स्पष्टमिदम् आं भगिनि आम् एतद् अधुनापि कार्यं न करोति अस्तु शिष्यः यदा स्वयं गच्छति तदा सः कर्ता शिष्यः ग्रामं गच्छति इति प्रयोगे यदा अन्यः गुरुः आगत्य तं प्रेरयति तदा पूर्वं यः कर्ता आसीत् गच्छति इत्यत्र यः कर्ता गच्छति निजरहितः नाम प्रेरणारहितः गच्छति इति तिङन्तप्रयोगः यः वर्तते तत्र प्रेरणारहितः गमधातुः तस्य प्रयोगे सति प्रेरणारहिते गमधातोः प्रयोगे यः कर्ता वर्तते कः कर्ता शिष्यः तस्य प्रेरणकर्तरि विद्यमाने कश्चन प्रेरकः आगतः कर्ता तदा पूर्वं यः कर्तृसंज्ञकः आसीत् तस्य कर्मसंज्ञा भवति गमयति इति निजन्तप्रयोगे सति गच्छति क्रियायां यः कर्ता सः गमयति क्रियायां निजन्तक्रियायां कर्मसंज्ञकः भवति स्पष्टं पुनः वदामि केवलः धातुः प्रयुक्तः तत्र यः कर्ता तस्य कर्तृसंज्ञकस्य कर्मसंज्ञा भवति कदा यदा धातुः निजन्तः भवति प्रेरणार्थे निजन्तः भवति तदा गच्छति इत्यत्र गमधातौ कर्ता यः शिष्यः तस्य गमयति इति गमि निजन्तधातोः प्रयोगे शिष्यम् इति कर्मसंज्ञकः भवति शिष्यः इति एवं सर्वत्र भवति वा सर्वत्र नाम एकेपि धातवः सन्ति तेभ्यः प्रेरणे अर्थे निच् प्रत्ययः कृतः तर्हि तेषां निजन्तानां प्रयोगे सर्वेषामपि पूर्वं कर्तृभूतानां निजन्ते कर्मसंज्ञा भवति वा इति चेत् न सर्वत्र न भवति कर्मसंज्ञा केषुचित् धातुषु प्रयुक्तेष्वेव कर्मसंज्ञा भवति के ते धातवः इति चेत् सूत्रमिदम् आरभते पाणिनिः गति बुद्धि प्रत्यवसानार्थ गति बुद्धि प्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अनिकर्ता सनौ इति सूत्रम् आरभते अत्र अस्मिन् सूत्रे ये उक्ताः तेषां प्रयोगे एव अणिकर्ता नाम अणि निज रहिते नि इत्यनेन निच् प्रत्ययः स्वीक्रियते अणिकर्ता प्रेरणार्थक निच रहिते यः कर्ता सः कर्ता नौ प्रेरणार्थक निजन्त प्रयोगे कर्मसंज्ञकः भवति इति वदति अवगतवन्तो वा कृपया पुनरेकवारं अणिकर्ता स नौ अणि नाम नि इत्यनेन निच् प्रत्ययः स्वीक्रियते प्रथमः निच् प्रत्ययः द्वितीयः सप्तमी विभक्त्याम् अस्ति वा सः एव नि नौ इति सप्तम्यन्तेन हरौ इति यथा तस्य नि इत्यस्य सप्तम्यन्तं नौ अणिकर्ता नाम अणि इत्यनेन निच् रहितः नि इत्यनेन निच् स्वीक्रियते अणि नाम न निच् निज रहिते
निच रहिते निच प्रत्यय रहिते गच्छति गम इति केवलस्य धातोः प्रयोगे निज रहिते प्रयोगे कर्ता यः कर्तृसंज्ञकः शिष्यः तस्य सः सः शिष्यः कर्तृसंज्ञकः नौ नौ इति निच् नि इत्यस्य सप्तम्यन्तप्रयोगः नौ इति निचि प्रयुक्ते सति गमि इति निजन्तप्रयोगे सति सः सः कर्तृसंज्ञकः शिष्यः कर्मसंज्ञकः भवति इति सूत्रं पुनः पश्यामः वयं सूत्रस्य एकैकम् अर्थम् एकैकस्य पदस्य अर्थं वयम् अनन्तरं विचारयामः एव सामान्यतया एषः अर्थः सिद्धः एतत् कीदृशं सूत्रं संज्ञासूत्रं कर्मसंज्ञा विधीयते अनेन सूत्रेण अतः इदं संज्ञासूत्रं का संज्ञा कर्मसंज्ञा कारके इति अधिकारः अस्ति अतः कारकसंज्ञापि अस्मिन् सूत्रे कति पदानि सन्ति चत्वारि कानि तानि गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् इति एकं पदम् अनिकर्ता द्वितीयं पदं सः तृतीयं नौ इति चतुर्थम् गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् इति इदमेकं सम्पूर्णं पदं षष्ठी बहुवचनान्तम् अत्र च समासः वर्तते अनिकर्ता इति प्रथमान्तं पदं प्रथमा एकवचनान्तं सः इति प्रथमा एकवचनान्तं नौ इति सप्तमी एकवचनान्तम् इति स्यात् अत्र सप्तमी बहुवचनान्तम् नौ इति सप्तमी एकवचनान्तम् सप्तमी एकवचनान्तम् इति समस्तं भवति हाइफन् मध्ये व्यवधानेन तथा सप्तमी एकवचनान्तं नौ इति सप्तमी एकवचनान्तं वर्तते अत्र कति पदानि सन्ति कानि तानि पदानि तेषां पदानां विभक्तिः वचनं किम् इति एतावता अधीतम् अनन्तरं सूत्रस्थानां पदानां विग्रहप्रदर्शनम् इति आरभ्य अत्र एकैकस्य पदस्य विग्रहवाक्यं प्रदर्शयति गति बुद्धि प्रत्यवसान इति एतेषां त्रयाणाम् आदौ द्वन्द्वसमासः क्रियते गति बुद्धि प्रत्यवसान अतः द्वन्द्वसमासः कथं गतिश्च बुद्धिश्च प्रत्यवसानश्च गतिबुद्धिप्रत्यवसानानि गतिबुद्धि अनन्तरं गतिबुद्धिप्रत्यवसानानि इति इदमेकं पदं यन्निष्पन्नं तस्य अर्थ इति शब्देन पुनः समासः अवगच्छन्ति खलु सर्वे अवगच्छम् गति बुद्धि प्रत्यवसान एतेषां त्रयाणाम् आदौ द्वन्द्वसमासः कृतश्चेत् गतिबुद्धि प्रत्यवसानानि इति समस्तं पदं बहुवचनान्तम् एकवचने बहुवचनान्तं प्रथमा विभक्तौ निष्पन्नं गतिबुद्धि प्रत्यवसानानि इति तस्य पुनः अर्थ इति शब्देन समासः क्रियते स च बहुव्रीहि समासः पूर्वं द्वन्द्वसमासः अनन्तरं बहुव्रीहि गति बुद्धि प्रत्यवसान एतेषां द्वन्द्वसमासः कृतः अनन्तरम् अर्थशब्देन बहुव्रीहि समासः क्रियते गतिबुद्धिप्रत्यवसानानि अर्थाः येषां ते गतिबुद्धिप्रत्यवसानार्थाः ते के धातवः कः अर्थः अस्य इति चेत् ये धातवः गतिबुद्धिप्रत्यवसानार्थकाः सन्ति ते अत्र गतिबुद्धिप्रत्यवसानार्थ इति शब्देन स्वीक्रियन्ते अर्थात् गत्यर्थाः धातवः बुद्ध्यर्थाः धातवः प्रत्यवसानार्थकाः धातवः प्रत्यवसानं नाम भोजनम् इति प्रत्यवसानं नाम कः अर्थः भोजनं गतिः नाम गमनं बुद्धिः नाम बुद्ध्यर्थकाः नाम ज्ञानार्थकाः गमनार्थकाः ज्ञानार्थकाः भोजनार्थकाः ये धातवः तेषां प्रयोगे इति अर्थः निष्पन्नः गति बुद्धि प्रत्यवसान इति एतेषां त्रयाणां द्वन्द्वः आदौ अनन्तरम् एतेषां त्रयाणाम् अर्थशब्देन बहुव्रीहि समासः अतः अयम् अर्थ इति शब्दः द्वन्द्वान्ते विद्यमान गतिबुद्धि प्रत्यवसान इति द्वन्द्वसमासस्य अन्ते अर्थशब्दः अस्ति अतः एषः अर्थशब्दः एकैकेन पदेन अन्वयं प्राप्नोति गति अर्थ
बुद्धि अर्थ प्रत्यवसान अर्थ इति एकैकम् अन्वयः गत्यर्थ बुद्ध्यर्थ प्रत्यवसानार्थ गत्यर्थकाः गतिः अर्थः यस्य धातोः सः गत्यर्थकः धातुः एतत् विग्रहवाक्यं केवलं भवदवगमनाय उच्यते वस्तुतः सूत्रे विद्यमानस्य पदस्य विग्रहवाक्यम् अत्र अस्माभिः दृष्टं किं गतिबुद्धि प्रत्यवसानानि अर्थाः येषां धातूनां ते धातवः गतिबुद्धि प्रत्यवसानार्थाः अत्र अर्थ इति शब्दः द्वन्द्वान्ते अस्ति अतः एकैकं तस्य अन्वयः प्राप्नोति तेन गत्यर्थाः बुद्ध्यर्थाः प्रत्यवसानार्थाः इति अर्थः सम्पन्नः स्पष्टमेतावत् आम् स्पष्टम् प्रत्यवसानमिति किं पुनरेकवारं वदतु किं पृच्छति प्रत्यवसानम् इति किं तद् प्रत्यवसानं भोजनं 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 नाम भुक्त्यर्थकाः भोजनार्थकाः तर्हि प्रत्यवसानम् इति किमर्थम् उक्तं किमर्थं यत्किञ्चित् तु वक्तव्यं खलु भोजनार्थ इति वा प्रत्यवसानार्थ इति वा यः कोऽपि वा वक्तव्यः अनेके अर्थाः सन्ति चेत् स एव किमर्थम् इति चेत् अन्यः कुतो न इति चेत् यः कोऽपि उक्तश्चेत् अन्यस्मिन् प्रश्नः भवति एवं न वा भोजनमिति ज्ञातः शब्दः आसीत् क्रियापदः ज्ञातः नाम भवता ज्ञातः प्रत्यवसान इति शब्दः भवता न ज्ञातश्चेत् सः नास्ति इति न सः ज्ञातः प्रसिद्धः एव परन्तु सम्प्रति सः न श्रूयते तावदेव एतत्तु नाम किमपि नास्ति तथा अनन्तरं सरलसंस्कृतम् इति आगतम् अतः तदाधारेण ग्रन्थाः लिख्यन्ते एतत्तु सरलसंस्कृत उद्यमानन्तरम् आगतम् इति नास्ति एषः ग्रन्थः अर्वाचीनः वर्तते अतः तदा सः शब्दः प्रसिद्धः एव अस्तु एवं गत्यर्थकाः बुद्ध्यर्थकाः प्रत्यवसानार्थकाः तत्र प्रत्यवसान इत्यनेन भुक्त्यर्थाः सर्वेपि स्वीक्रियन्ते अतः पानार्थकानामपि ग्रहणं खादनम् एतेषां सर्वेषामपि ग्रहणं भवति इति व्याख्यातारः वदन्ति स्पष्टमिदम् आम् स्पष्टम् अनन्तरं शब्दकर्म शब्दः कर्म शब्दः यः वर्तते सः कर्मत्वेन भवेत् यस्मिन् धातौ सः धातुः शब्दकर्मः धातुः तस्य प्रयोगे अपि निजरहिते यः कर्ता तस्य निजन्ते कर्मसंज्ञा भवति इति वदति गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अकर्मकानाम कः इति चेत् अविद्यमानं कर्म न विद्यते कर्म येषां ते अकर्मकाः अवगतम् अकर्मका नाम के सन्ति येषां कर्म न विद्यते ते अकर्मकाः पूर्वं पठितं खलु अकर्मकशब्दस्य व्युत्पत्तिः अधीता खलु अकर्मका नाम येषां कर्म न दृश्यते ते अकर्मकाः गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्म इति एतेषां त्रयाणाम् अपि विग्रहवाक्यं समासः दृष्टः अनन्तरं शब्दकर्म अकर्मकाणाम् अनिकर्ता इत्यस्य पुनः विग्रहवाक्यम् अनिकर्ता शब्दकर्म इति पुनरेकवारं शब्दः कर्मत्वेन अस्ति यस्य धातोः सः शब्दकर्मः धातुः ते शब्दकर्माणः धातवः अवगतम् शब्दः नाम वेदादयः शब्दाः ये सन्ति ते धातौ कर्मत्वेन यदि भवन्ति ते धातवः शब्दकर्माणः इति स्पष्टम् आम् स्पष्टम् अनन्तरं गतिबुद्धि प्रत्यवसानार्थ एतेषां सर्वेषामपि पुनः समासः अत्र गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म कर्मकाणाम् इति एतावत् एकं पदम् इति खलु पठितं
अतः एतावता एतेषु एकैकस्य पुनः विग्रहवाक्यं समासं दृष्टवन्तः। अधुना सम्पूर्णम् एतेषां सर्वेषामपि पुनः समासः द्रष्टव्यः। कः सः समासः इति चेत् अयं पुनः द्वन्द्वः एव। गतिबुद्धिप्रत्यवसानार्थाश्च शब्दकर्माणश्च अकर्मकाश्च इति एतेषां सर्वेषामपि अधुना समासः द्वन्द्वः क्रियते। तेन गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाः इति सम्पन्नं। तेषां गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् इति समस्तपदम् एतत् सम्पन्नम्। अनन्तरम् अणिकर्ता इति वर्तते, तस्य विग्रहवाक्यम् अणि इति एकः समासः, अणिकर्ता इति एकः समासः। यथा किं वदामः, रामलक्ष्मणयोः पिता रामलक्ष्मणपिता इति यदि वदामः, रामश्च लक्ष्मणश्च रामलक्ष्मणौ, तयोः पिता रामलक्ष्मणपिता इति वा तथा वदामः खलु। तथा अत्र आदौ कश्चन समासः, अनन्तरम् अन्यः समासः, एकस्मिन्नेव समस्ते पदे अन्यः अपि समासः अन्तर्भूतः वर्तते। अतः अणिकर्ता इत्यत्र अणि इति एकः समासः, अणिकर्ता इति सम्पूर्णः एकः समासः। अणिः इति कः समासः? न निः अणिः इति नै तत्पुरुषसमासः। अणेः कर्ता अणिकर्ता इति षष्ठी तत्पुरुषसमासः। अनाथनाथः इति वत्। अनाथनाथः इति वत्। अविद्यमानः नाथः, यस्य नाथः नास्ति सः अनाथः, अनाथानां नाथः। एवं बहूनि प्रसिद्धानि वर्तन्ते। अगजाननपद्मार्कम्, अगजाननपद्मार्कम् इत्यत्र अनेके समासाः सन्ति। न गच्छति इति अगः, अगात् जायते जाता इति अगजा, अगजायाः आननम् अगजाननम्, अगजाननस्य पद्म अगजाननमेव पद्म, अगजाननपद्म, अगजाननपद्मस्य अर्कः इव अगजाननपद्मार्क, एतावदेव खलु अगजाननपद्मार्क इति। अवगतं वा न वा? आम्। एकस्मिन्नेव समस्ते पदे अनेकानि इतोपि समस्तानि पदानि भवन्ति। स्पष्टमेतावत्? बहूनि उदाहरणानि भवन्ति तथा वयं वाङ्मयं पश्यामश्चेत्। एवं गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणिकर्ता एतावत्पर्यन्तं विग्रहवाक्यान्यपि दृष्टानि, समासः अपि दृष्टः। अनन्तरं सूत्रार्थः कः इति पुनः अग्रिमायां कक्षायां विचारयामः। तावता प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। सन्ति वा प्रश्नाः केऽपि? शब्दकर्म इत्यस्य एकम् उदाहरणं वेदमध्यापयद् विधिम् इति प्रसिद्धं, तत्रैव कौमुद्यां दत्तम् इदम् उदाहरणं। विधिं वेदमध्यापयत्, विधि नाम ब्रह्मा, ब्रह्माणं हरिः वेदमध्यापयत्। वेद इति अत्र शब्दः वर्तते, तत् कर्मत्वेन अस्ति अध्या अति पूर्वक एण धातोः निजन्तप्रयोगे। स्पष्टम्? इतोपि यदा वयं सूत्रस्य उदाहरणानि पश्यामः, विवरणं च पश्यामः, तदा इतोपि विवरणम् आयास्यति। अधुना सूत्रार्थः सम्पूर्णतया नावगतः खलु, अतः तदा विचारयामः तत्। अस्तु। अन्ये केचन प्रश्नाः पूर्वं ये पाठितेषु अंशेषु सन्ति वा, अथवा अधुना पाठितेषु क्वचित् प्रश्नाः संशयाः सन्ति वा? पूर्वं पठितं वार्तिकविषये मम प्रश्नद्वयम् अस्ति। पृच्छतु।
प्रथमं गोदोहमास्ते इति एकक्षणम् अहं विस्मृतवान् एकक्षणम्